गर्गस्य वचनं श्रुत्वा रुतवाक् क्रोधमूर्छितः रेवतीं तु शशापासो व्योम्नः पततो रेवती दत्तेशाप्येतु तेनाथ पूष्णो भञ्च पपातकात् कुमुदाद्रौ भासमानं सर्वलोकस्य पश्यतः ख्यातोरैवत कश्चाभूत् तत्पातात् कुमुदाचलः अतीव रमणीयश्च तत प्रभृति सोऽप्यभूत् दत्त्वा शापं च रेवत्यै गर्गोक्तविधिना मुनिः समाराध्याम्बिकां देवीं सुखसौभाग्यभागभूत् स्कन्दो उवाच रेवद्रुक्षस्य यत्तेजस्तस्माज्जाता तु कन्यका रूपेणा प्रतिमालोके द्वितीया श्रीरिवाभवत् अथ तां प्रमुचकन्यां रेवती कान्तिसम्भवां दृष्ट्वा नाम चकारास्य रेवतीति मुदा मुनिः निन्येत स्वाश्रमे चैनां पोषयामास धर्मतः ब्रह्मर्षि प्रमुक्षो नाम कुमुदाद्रौ सुतामिव अथ कालेन च प्रौढां दृष्ट्वा तां रूपशालिनीं स मुनिश्चिन्तयामास कोऽस्य योग्यो वरो भवेत् बहुधान्वेषयंस्तस्य न स साधोचितं पतिं ततोऽग्निशालां संविश्य मुनेस्तुष्टावपावकं कन्यावरं तदाशंस प्रीतस्तमपि हव्यवाट् धर्मिष्ठो बलवान् वीरः प्रियवागपराजितः दुर्धमो भविता भर्ता मुनेस्या पृथिवीपति इति श्रुत्वा वचो वह्निः प्रसन्नो भून्मुनिस्तदा दैवदाकेटकव्याजात् तत्क्षणादागतो नृपः दुर्दमो नाम मेधावी तस्याश्रमपदं मुनेः पुत्रो विक्रमशीलस्य बलवान् वीर्यवत्तरः कालिन्दी जठरे जातः प्रियव्रतकुलोद्भवः मुनिराश्रममाविश्य तमदृष्ट्वा महामुनिम् आमन्त्र्य तां प्रिये चेति रेवतीं पृष्टवान् नृपः राजोवाच महर्षिर्भगवान् स्मादाश्रमात् क्व गतप्रिये तत्पादौ द्रष्टुमिच्छामि वद कल्याणि तत्त्वतः कन्योवाच अग्निशालामुपगतो महाराज महामुनिः निश्चक्रामाश्रमात्तूर्णं राजाप्याकर्ण्यतद्वचः अथाग्निशालाद्वारस्थं राजानं दुर्दमं मुनिः राजलक्षणसंयुक्तम् अपश्यत् प्रश्रयानतं प्रणनाम च तं राजा मुनिशिष्यमुवाचः गौतमानीयतामार्ग्य
मर्ग्ययोग्योऽस्ति भूपतिः आगतश्चिरकालेन जामातेति विशेषतः इत्युक्त्वार्घ्यं ददौ तस्मै सोऽपि जग्राहचिन्तयन् मुनीरासनमासीनं गृहीतार्घ्यं च भूपतिम् आशीर्भिरभिन्द्याथ कुशलं चाप्यपृच्छत् अपि तेनामयं राजन् बले कोशे सुहृत्सु च भृत्ये मात्ये पुरे देशे तथात्मनि जनाधिप भार्यास्ति ते कुशलिनी यत सात्रैव तिष्ठति अथो न पृच्छां यस्यास्ते चान्यासां कुशलं वद राजोवाच भवस्त्वत्प्रसादेन सर्वत्र नामयं मम एतत् कुतूहलं ब्रह्मन् मद्भार्या कात्र वेद्यते ऋषिर्वाच रेवती नाम ते भार्या रूपेण प्रतिमा भुवि विद्यतेऽत्र कथं पत्नीं तां न वेत्से महीपते राजोवाच सुभद्राद्यास्तु या भार्या मम सन्ति गृहे विभो जानामि तास्तु भगवन् नैव जानामि रेवतीं ऋषिर्वाच प्रियेति साम्प्रतं राजं त्वयोक्ता या महामते सा विस्मृता क्षणादेव या ते श्लाघ्यतमा प्रिया राजोवाच त्वयोक्तं यन्मृषा तन्नो तथैव मन्त्रिता मया मुने दुष्टो न मे भावः कोपं मा कर्तुमर्हसि